சுவாமி கூரத்தாழ்வான் அருளிச் செய்திருக்கிற 5 ஸ்தோத்திரங்களுக்குள்ளே மூன்றாவதான ஸ்ரீ சுந்தரபாகுஸ்தவம். ஸ்ரீவத்ஸசின்னமிஸ்ரேப்யோ நமவுக்திமதீமஹே யதுக்தயஸ்த்ரயீ கண்டே யாந்தி மங்களசூத்ரதாம். ஸ்ரீமந்தௌ ஹரிச்சரணௌ சமாஸ்ரிதோஹம் ஸ்ரீராமாவரஜமுனீந்திரலப்தபோதः நிர்பீகஸ்ததைஹ சுந்தரோருபாஹும் स्तोष्ये तच्चरणविलोकनाभिलाषी. सुन्दरायतभुजं भजामहे वृक्षषण्डमयमद्रिमास्थितं यत्र सुप्रथितनूपुरापघातीर्थम् अर्थितफलप्रदं विदुः. क्वचित्त्वरितगामिनी क्वचन मन्दमन्दालसा क्वचित् स्खलितविह्वला क्वचन पेनिलासारवा पतन्त्यपि किल क्वचिद् व्रजति नूपुराह्वानदी सुसुन्दरभुजाह्वयं मधुनिपीयमत्ता यदा. उददिघमन्दराद्रिमथि मन्थनलब्धपयो मधुररसेन्दिराह्वसुध सुन्दरधोपरिघम् अशरणमादृशात्मशरणं शरणार्थिजनप्रवणधियं भजेम तरुषण्डमयाद्रिपतिम्. शशधररिङ्खणाड्यशिकम् उच्छिखरप्रकरं तिमिरनिभप्रभूततरुषण्डमयं भ्रमदम् वनगिरिमावसन्तमुपयामि हरिं शरणम् भिदुरितसप्तलोकसुविशृङ्खलशङ्खरवम्. यत्तुङ्गशृङ्गविनिषङ्गिसुराङ्गनानां न्यस्तोर्ध्वपुण्ड्रमुखमण्डनमण्डितानां दर्पण्यभूद्धृतमपाङ्कशशाङ्गपृष्ठं तद्धाम सुन्दरभुजस्य महान्वनाद्रिः. यदीयशिखरागतां शशिकलां तु शाकां मृगाः निरीक्ष्य हरशेखरी भवनमामृशन्तस्ततः स्पृशन्ति न हि देवतान्तरसमाश्रितेति स्फुटं स एष सुमहातरुव्रजगिरिर्गृहं श्रीपतेः. सुन्दरधोर्दिव्याज्ञालम्भनकातरवशानुयायिनी करिणी प्रणयजकलह समाधिर्यत्र वनाद्रिः स एष सुन्दरदोष्णः स एष सौन्दर्यनिधेर्धृतश्रियः वनाचलो नाम सुधाम यत्र हि भुजङ्गराजस्य कुलस्य गौरवात् न खण्डिता कुण्डलिनः शिखण्डिभिः. वृषगिरिरयमच्युतस्य यस्मिन् स्वमतमलङ्घयितुं परस्परेभ्यः खगपतिचरणौ खगाः शपन्ते भुजगपतेर्भुजगाश्च सर्व एव. हरिकुलमखिलं हनूमदङ्घ्रिं स्वकुलभजां भवतस्तथैव बल्लाः निजकुलपजटायुषश्च गृध्राः स्वकुलपतेश्च गजा गजेन्द्रनाम्नः. वकुलधरसरस्वती विषक्तस्वररसभावयुतासु किन्नरीषु द्रवति दृषदपि प्रसक्तगानास्विहवनशैलतटेषु सुन्दरस्या. भृङ्गी गायति हंसताळनिभृतं तत्पुष्णती कोकिलाभ्युद्गायत्यत वल्लितल्लजमुखात् आस्रं मधुस्यन्धते. निष्पन्धस्तिमिताः कुरङ्गरतयः शीतं शिलासैकतं सायान्ने किल यत्र सुन्दरभुजस्तस्मिन् वनक्ष्माधरे. पीताम्बरं वरदशीतलदृष्टिपातमाजानुलम्बिभुजमायत कर्णपाशं श्रीमन्महावनगिरीन्द्रनिवासदीक्षं लक्ष्मीधरं किमपि वस्तु ममाविरस्तु. जनिजीवनाप्ययविमुक्तयो यतो जगतामिति श्रुतिशिरस्सु गीयते तदिदं समस्तदुरितैकभेषजं वनशैलसम्भवमहं भजे महः। सद्ब्रह्मात्मपदैस्त्रयी शिरसि यो नारायणोक्त्या तथा व्याख्यातो गतिसाम्यलब्धविषयानन्यत्व बोधोज्ज्वलैः निस्तुल्याधिकमद्वितीयममृतं तं पुण्डरीके क्षणं प्रारूढश्रियमाश्रये वनगिरे कुञ्जोदितं सुन्दरम्। पतिं विश्वस्यात्मेश्वरमिति परं ब्रह्म पुरुषः परं ज्योतिस्तत्त्वं परमिति च नारायण इति श्रुतिर्ब्रह्मेशाधीन् तदुदितविभूतिंस्तु गृणति यमाहारूढश्रीः स वनगिरिधामा विजयते। पृथिव्याद्यात्मान्तं नियमयति यस्तत्त्वनिकरं तदन्तर्यामी तद्वपुरविधितस्तेन भगवान् स एष स्वैश्वर्यं न विजहदशेषं वनगिरिं समद्यासीनो नो विशतु हृदयं सुन्दरभुजः। प्रत्यगात्मनि कदाप्यसम्भवद्भूमभूमिमभिवक्ति यं श्रुतिः तं वनाद्रिनिलयं सुसुन्दरं सुन्दरायतभुजं भजामहे। वन्देय सुन्दरभुजं भुजगेन्द्रभोगसक्तं महावनगिरिप्रणयप्रवीणं यं तं विदुर्दहरमष्टगुणोपजुष्टम् आकाशमौपनिषधीषु सरस्वतीषु यत्स्वायत्तस्वरूपस्थितिकृतिकनिजेच्छानियाम्यस्वशेषानन्ताशेषप्रपञ्चः ततैह चिदिवाचिद्वपुर्वाचि शब्दैः विश्वैः शब्दैः प्रवाच्यो हतवृजिनतया नित्यमेवानवद्यः तं वन्दे सुन्दराह्वं वनगिरिनिलयं पुण्डरीकायताक्षम्। गुणजं गुणिनो हि मङ्गलत्वं प्रमितं प्रत्युत यत्स्वरूपमेत्य तमनन्तसुखावबोधरूपं विमलं सुन्दरबाहुमाश्रयामः। अतिपतितावधिस्वमहिमानुभवप्रभवत् सुखकृतनिस्तरङ्गजलधीयितनित्यदशं प्रतिभटमेव हेयनिकरस्य सदा प्रतिमं हरिमिह सुन्दराह्वमुपयामि वनाद्रितटे। सदा षाड्गुण्याख्यैः पृथुलबलविज्ञानशकनप्रभावीर्यैश्वर्यैः अवधिविधुरैरेधितदशं द्रुमस्तोमक्ष्माभृत् परिसरमहोद्यानमुदितं प्रपद्येद्यारूढश्रियमिममहं सुन्दरभुजम्। सौशील्याश्रितवत्सलत्वमृदुता सौहार्दसाम्यार्जवैः धैर्यस्थैर्यसुवीर्यशौर्यकृतिता गाम्भीर्यचातुर्यकैः सौन्दर्यान्वितसौकुमार्यसमता लावण्यमुख्यैर्गुणैः देवश्रीतरुषण्डशैलनिलयो नित्यं स्थितः सुन्दरः। येष्वेकस्य गुणस्य विभृडपि वै लोकोत्तरं स्वाश्रयं कुर्यात्तादृशवैभवैरगणितैर्निस्सीमभूमान्वितैः नित्यैर्दिव्यगुणैस्ततोऽधिकशुभत्वैकास्पदात्माश्रयैः इत्थं सुन्दरबाहुमस्मि शरणं यातो वनाद्रीश्वरम्। सदा समस्तं जगदीक्षते हि यः प्रत्यक्षदृष्ट्या युगपद्भुवा स्वतः स ईदृशज्ञाननिधिर्निधिस्तु नः सिंहाद्रिकुञ्जेषु चकास्ति सुन्दरः। ऐश्वर्यतेजोबलवीर्यशक्तयः कीदृग्विधाः सुन्दरबाहुसंश्रयाः योऽसौ जगज्जन्मलयस्थितिक्रियाः सङ्कल्पतोऽल्पादुपकल्पयत्यजः। यत्कल्पायुतभोगतोऽपि कृशतां यायान्न तावत्फलम्। येष्वेकस्य तथा विधैः सततजैरंहोभिरुत्सीमभिः अस्ताधाविह संसृतावुपचितैश्छन्नं सुसन्नं जनम् सन्नत्या क्षमते क्षणात् वनगिरिप्रस्थप्रियः सुन्दरः। यज्जातीयो यादृशो यत्स्वभावः पादच्छायां संश्रितो योऽपि कोऽपि तज्जातीयस्तादृशस्तत्स्वभावः श्लिष्यत्येनं सुन्दरो वत्सलत्वात्। निहीनो जात्या वा वृषमकुशलैर्वा स्वचरितैः पुमान् वै यः कश्चित् बहुतृणमपि स्यादगुणतः। भजन्तं तं पश्येद्भुजगपतिना तुल्यमपि यः वनाद्रिप्रस्थस्तः स मम शरणं सुन्दरभुजः। एकैकमङ्गलगुणानुभवाभिनन्दम् ईदृक्त्वियानिति च सुन्दरदोष्णिकृष्णे ते येष तन्त्विति नियन्तु मनाश्रुतिर्है नैवैष वाङ्मनसगोचर इत्युदाह। अब्जपादमरविन्दलोचनं पद्मपाणितलमञ्जनप्रभं सुन्दरोरुभुजमिन्दिरापतिं वन्दिशीयवरदं वनाद्रिगम्। कनकमरतकाञ्चनद्रवाणां मथनसमुत्थितसारमेलनोत्थं जयति किमपि रूपमस्य तेजः वनगिरिनन्दनसुन्दरोरुबाहोः। किं नु स्वयं स्वात्मविभूषणं भवनसावलङ्कार इतीरितो जनैः वर्धिष्णुबालद्रुमषण्डमण्डितं वनाचलं वा परितः प्रसादयन्। सुखस्पर्शैर्नित्यैः कुसुमसुकुमाराङ्गसुखदैः सुसौगन्ध्यैर्दिव्याभरणगणदिव्यायुधगणैः अलङ्कार्यैः सर्वैर्निगदितमलङ्कार इति यः समाख्यानं दत्ते स वनगिरिनाथोऽस्तु शरणम्। मकुटमकुटमालोत्तंसचूडाललामस्वलकतिलकमालाकुण्डलैः सोर्ध्वपुण्ड्रैः मणिवरवनमालाहारकेयूरकण्ठ्यैः तुलसीकटककाञ्ची नूपुराद्यैश्च भूषैः असिजलजरताङ्गैः शार्ङ्गकौमोदकीभ्याम् अगणितगुणजालैरायुधैरप्यथान्यैः सततविततशोभं पद्मनाभं वनाद्रेः उपवनसुखलीलं सुन्दरं वन्दिशीये। आजानजस्वगतबन्धुरगन्धलुब्धभ्रां यद्विदग्धमधुपालि सदेशकेशं विश्वाधिराज्यपरिबर्ह किरीटराजं हयि सुन्दरस्य बत सुन्दरमुत्तमाङ्गम्। अन्धं तमस्तिमिरनिर्मितमेव यत्स्यात् तत्सारसाधितसुतन्त्वतिवृत्तवार्तम् ईशस्य केशवहरेरलकालिजालं तत्तुल्यकुल्यमधुपाढ्यमहावनस्य। जुष्टाष्टमीकज्वलदिन्धुसन्निभं धृतोर्ध्वपुण्ड्रं विलसद्विशेषकं भूम्नाललाटं विमलं विराजते वनाद्रिनाथस्य समुश्रितश्रियः। सुचारुचापद्वयविभ्रमं भ्रुवोः युगं सुनेत्राह्वसहस्रपत्रयोः उपान्तगं वा मधुपावलीयुगं विराजते सुन्दरबाहुसंश्रयम्। अतीर्घमप्रेमधुघं क्षणोज्ज्वलं न चोरमन्तःकरणस्य पश्यताम् अनुब्जमब्जं नु कथं निदर्शनं वनाद्रिनाथस्य विशालयोर्दृशोः। प्रश्चोतत्प्रेमसारामृतरससुळकप्रक्रमप्रक्रियाभ्यां विक्षिप्तालोकितोर्मिप्रसरणमुषितस्वान्तकान्ताजनाभ्यां विश्वोत्पत्तिप्रवृत्तिस्थितिलयकरणैकान्तशान्तक्रियाभ्यां देवोऽलङ्कारनामा वनगिरिनिलयो वीक्षतामीक्षणाभ्याम्। प्रेमामृतौघपरिवाहि महाक्षिसिन्धुमध्ये प्रबद्धसमुदञ्चित सेतुकल्पा ऋज्वी सुसुन्दरभुजस्य विभाति नासा कल्पद्रुमाङ्कुर निभावनशैलभर्तुः व्याभाषिताभ्यधिकनन्दनबन्धनर्धी मन्दस्मितामृतपरिस्रवसंस्तवाढ्यम् आभाति विद्रुमसमादरमास्यमस्य देवस्य सुन्दरभुजस्य वनाद्रिभर्तुः यशोदाङ्गुल्यग्रोन्नमिदशुभुकाघ्राणमुदितौ कपोलावद्यापि ह्यनुपरत तद्धर्षघमकौ विराजेते विश्वग्विदतसहकारासवरसप्रमाध्यद्भृङ्गाढ्य द्रुमवनगिरेः सुन्दरहरेः व्यालम्बिकुण्डलमुदग्रसुवर्णपुष्पनिष्पन्नकल्पलतिकायुगळानुकारम् यत्कर्णपाशयुगळं निगळं धियां नः सोऽयं सुसुन्दरभुजो वनशैलभूषा सदंस संसञ्जितकुन्तलान्तिकावतीर्णकर्णाभरणाढ्यकन्धरः सुबन्धुरस्कन्धनिबन्धनो युवा सुसुन्दरः सुन्दरधोर्विजृम्भते व्यूढगूढभुजजतृमुल्लसद्गम्पु कन्धरधरं धराधरम् वृक्षषण्डमयभूभृतस्तटे सुन्दरायतभुजं भजामहे मन्दरभ्रमणविभ्रमोद्भटाः सुन्दरस्य विलसन्ति बाहवः इन्दिरासमभिनन्दबन्धनाः चन्दनागरुविलेपभूषिताः जाकिणाङ्गपरिकर्मधर्मिणो भान्ति सुन्दरभुजस्य बाहवः पारिजातविटपायितर्ध्यः प्रार्थितार्थपरिधानदीक्षिताः सागराम्बरतमालकाननश्यामलर्धय उदारपीवराः शेषभोगपरिभोगभागिनस्तन्निभावनगिरीशितुर्भुजाः अहमहमिका भाजो गोवर्धनोद्धृतिनर्मणि प्रमथनविधावब्धेर्लब्धप्रबन्धसमक्रियाः अभिमतबहुभावाः कान्ताभिरम्भणसम्भ्रमे वनगिरिपतेर्बाहाः शुम्भन्ति सुन्दरधोर्हरे श्रीमद्वनाद्रिपतिपाणितलाब्जयुग्मम् आरूढयोर्विमलशङ्खरताङ्गयोस्तु एकोऽब्जमाश्रित इवोत्तमराजहंसः पद्मप्रियोऽर्कैव तत्समितो द्वितीयः लक्ष्म्याः पदं कौस्तुभसंस्कृतञ्च श्रीवत्सभूमिर्विमलं विशालम् विभाति वक्षो वनमालयाढ्यं वनाद्रिनाथस्य सुसुन्दरस्य सौन्दर्यामृतसारपूरपरिवाहावर्तघर्तायितम् यातः किञ्च विरिञ्च सम्भवनभूम्यं भोजसम्भूतिभूः नाभिशुम्भति कुम्भिकुम्भनिभनिर्भातस्तनस्वर्वधूसम्भुक्त द्रुमषण्डशैलवसतेरारूढलक्ष्म्या हरेः सुन्दरस्य किल सुन्दरबाहो श्रीमहातरुवनाचलभर्तुः हन्त यत्र निवसन्ति जगन्ति प्रापितक्रशिमतत्तनुमध्यम् पिष्टदुष्टमधुकैटभकीटौ हस्तिहस्तयुगळाभसुवृत्तौ राजतः क्रमकृशौ च सधूरु सुन्दरस्य वनभूधरभर्तुः यौवनवृषककुदोद्भेदनिभं नितरां भाति विभोरुभयं जानुशुभाकृतिकम् सुन्दरभुजनाम्नो मन्दरमथिताब्धेः चन्दनवनविलसत् कन्दरवृषभपतेः अधोमुखन्यस्तपदारविन्दयोः उदञ्चितोदात्तसुनालसन्निभे विलङ्घ्य जङ्घे क्वनुरंहतो दृशौ वनाद्रिनाथस्य सुसुन्दरस्य मे सुसुन्दरस्यास्य पदारविन्दे पदारविन्दाधिकसौकुमार्ये अतोऽन्यथा ते बिभ्र्यात्कथं नु तदासनं नाम सहस्रपत्रम्। सौन्दर्यमार्धवसुगन्धरसप्रवाहैः यते हि सुन्दरभुजस्य पदारविन्दे अम्भोजडम्भपरिरम्भणमभ्यजैष्टां तद्वै पराजितमिमे शिरसा बिभर्ति। ये ते बत सुन्दराह्वयजुषः पादारविन्दे शुभे यन्निर्णेजसमुत्थितत्रिपथगा स्रोतस्सु किञ्चित् किल धत्तेऽसौ शिरसा ध्रुवस्तदपरं स्रोतो भवानीपति यस्यास्यालकनन्दिकेति निजगुर्नामैव मन्वर्थकम्। आम्नायकल्पलतिकोत्थसुगन्धिपुष्पं योगीन्द्रहार्धसरसीरुहराजहंसम् उत्पक्वधर्मसहकारफलप्रकाण्डं वन्देय सुन्दरभुजस्य पदारविन्दम्। सुसुन्दरस्यास्य तु वामनाकृतेः क्रमत्रयप्रार्थिनि मानसे किल इमे पदे तावदिहासहिष्णुनी विचक्रमाते त्रिजगत्पदद्वये। सौन्दर्यसारामृतसिन्धुवीचि श्रेणीषु पादाङ्गुलिनामिकासु न्यकृत्य चन्द्रश्रियमात्मकान्त्या नखावली शुम्भति सुन्दरस्य। यो जातक्रशिमामली च शिरसा सम्भावितः शम्भुना सोऽयं यच्चरणाश्रयी शशधरो नूनं नखव्याजतः। पूर्णत्वं विमलत्वमुज्ज्वलतया सार्धं बहूत्वं तथा यातस्तं तरुषण्डशैलनिलयं वन्दामहे सुन्दरम्। यस्याः कटाक्षणमनुक्षणमीश्वराणाम् ऐश्वर्यहेतुरिति सर्वजनीनमेतत् श्रीस्सेति सुन्दरनिषेवणतो निराहु तं हि श्रियश्रियमुदाहुरुदारवाचः। दिव्याचिन्त्यमहाद्भुतोत्तमगुणैस्तारुण्यलावण्यकप्रायैरद्भुतभाव गर्भसतता पूर्वप्रियैर्विभ्रमैः रूपाकारविभूतिभिश्च सदृशीं नित्यानपेतां श्रियं नीलां भूमिमभीतृषीं रमयिता नित्यं वनाद्रीश्वर। अन्योन्यचेष्टितनिरीक्षणहार्दभावप्रेमानुभावमधुरप्रणयप्रभावः अजस्रनव्यतरदिव्यरसानुभूतिः स्वां प्रेयसीं रमयिता वनशैलनाथः। सुन्दरस्य वनशैलवासिनो भोगमेव निजभोगमाभजन् शेष एष इति शेषताकृतेः प्रीतिमान हि पतिस्वनामनी। वाहनासनवितानचामराध्याकृतिः खगपतिस्त्रयीमयः नित्यदास्यरतिरेव यस्य वै एष सुन्दरभुजो वनाद्रिगः। वनाद्रिनाथस्य सुसुन्दरस्य वै प्रभुक्तशिष्टास्यथ सैन्यसत्पतिः समस्तलोकैकधुरन्धरः सदा कटाक्षवीक्ष्योऽस्य च सर्वकर्मसु। छत्रचामरमुखाः परिच्छदाः सूरयः परिजनाश्च नैत्यगाः सुन्दरोरुभुजमिन्धते सदा ज्ञानशक्तिमुखनित्यसद्गुणाः। द्वारनाथ गणनाथ तल्लजाः पारिषद्य पदभागिनस्थता मामकाश्च गुरवः पुरातनाः सुन्दरं वनमहीद्रघं श्रिताः। ईदृशैः परिजनैः परिच्छदैः नित्यसिद्धनिजभोगभूमिकः सुन्दरो वनगिरेस्तटीषु वै रज्यते सकलदृष्टिगोचरः। आक्रीडभूमिषु सुगन्धिषु पौष्पिकीषु वैकुण्ठधामनि समृद्धसुवापिकासु श्रीमल्लतागृहवतीषु यथा तथैव लक्ष्मीधरः सजति सिंहगिरेस्तटीषु। आनन्दमन्दिरमहामणिमण्डपान्तः लक्ष्म्या भुवाप्यहि पतौ सह नीलया च निस्सङ्ख्यनित्यनिजदिव्यजनैकसेव्यः। नित्यं वसन् सजति सुन्दरदोर्वनाद्रौ। प्रत्यर्थिनि त्रिगुणकप्रकृतेरसीम्नि वैकुण्ठधामनि परम्बरनाम्नि नित्ये। नित्यं वसन् परमसत्त्वमयेऽपि अतीतयोगीन्द्रवाङ्मनस एष हरिर्वनाद्रौ। लोकान् 14 दधत्किल सुन्दरस्य पङ्क्तिगुणोत्तरितसप्तवृतीदमण्डम्। अण्डानि चास्य सुसदृंषि परशतानि क्रीडाविधेरिह परिच्छद तामगच्छन्। सुरनरतिर्यगादिबहुभेदकभिन्नमिदं जगधत चाण्डमण्डवरणानि च सप्त तथा गुणपुरुषौ च मुक्तपुरुषाश्च वनाद्रिपते। उपकरणानि नर्मविधये हि भवन्ति विभोः ज्ञानिनः सततयोगिनो हि ये सुन्दराङ्घ्रिपरभक्तिभागिनः। मुक्तिमाप्य परमां परे पदे नित्यकिङ्करपदं भजन्ति ते। देवस्य सुन्दरभुजस्य वनाद्रिभर्तुः हैशीलवत्वमथवाश्रितवत्सलत्वम्। ऐष स्वभावमजहद्भिरिहावतारैः यो लञ्चकार जगदाश्रिततुल्यधर्मा। सिंहाद्रिनाथ तव वाङ्मनसातिवृत्तं रूपं त्वतीन्द्रियमुदाहरहस्यवाणी। एवञ्च न त्वमिह चेत्समवातरिष्यः त्वज्ञानभक्तिविधयोऽद्यमुदा भविष्यन्। ये भक्ता भवदेकभोगमनसोऽनन्यात्मसञ्जीवनाः तत्संश्लेषण तद्विरोधिनिधनाद्यर्थं वनाद्रीश्वर। मध्येण्डं यदवातरः सुरनराद्याकारदिव्याकृतिः तेनैव त्रिदशैर्नरैश्च सुकरं स्वप्रार्थितप्रार्थनम्। श्रीमन्महावनगिरीशविधीशयोस्ते मध्ये तु विष्णुरिति यः प्रथमावतारः। तेनैव चेत्तव महिम्नि जनाः किलान्दाः त्वन्मत्स्यभावमवगम्य कथं भवेयुः। हे देव सुन्दरभुज त्वमिहाण्डमध्ये सौलभ्यतो विसदृशं चरितं महिम्नः। अङ्गीकरोषि यदि तत्र सुरैरमीभिः साम्यान्निकर्षपरिपालनमेव साधु। इहावतीर्णस्य वनाद्रिनाथ ते निगूहतस्वं महिमानमैश्वरम्। उमापतेः किं विजयप्रियङ्करः प्रियङ्करावेन्द्रजितस्त्रबन्धना। पुच्छोत्पुच्छनमूर्च्छनोद्धदिदुतस्व्यावर्तितावर्तवत् संवर्तार्णवनीरपूरविलुठत्पाठीन दिव्याकृतेः। सिंहाद्रीशनवैभवं तव कथं स्वालक्ष्यमालक्ष्यते पद्माक्षस्य जुगुक्षतोऽपि विभवं लक्ष्मीधराधोक्षज। साचलावटतटाकदीर्घिका जाह्नवी जल विवर्धितक्षये शृङ्गसङ्गमितनौर्मनोरभूः अग्रतोण्डज वपुर्हि सुन्दर। प्रलयजनीरपूरपरिपूरितस्वनिलयावसन्नवदनभ्रमदशरण्यभूतशरणार्थिनाकि शरणं भवन् स्वकृपया। चलधुदधीरिताम्बुकलुषीक्रियाढ्यगमनस्वपृष्ठविधृताचलकुलयेष मीनतनुरत्र सुन्दरभुजो वनाद्रिनिलयः। स्वपृष्ठे पृष्ठाद्रिभ्रमणकरणैः किञ्च फणिनः विकृष्टिव्याकृष्टिव्यतिविधुतदुग्धाब्धिचलितैः। अविष्पन्धो नन्दन् विकसधरविन्देक्षणरुचिः पुराभूः प्रियतमहरे कश्चपवपुः। जगत्प्रलीनं पुनरुद्दिधीर्षतः सिंहक्षितिक्षिन्निलयस्थ सुन्दर। पुरावराहस्य तवेयमुर्वरा दंश्राह्वयेन्दोः किल लक्ष्मलक्षिता। न वायुः पस्पन्दे ययतु रथवास्तं शशिरवी दिशो नश्यन् विश्वापि अचलदचला साचलकुला। नभश्च प्रश्योति क्वतिथमपि पादो नरहरौ। त्वयि स्तम्भे शुम्भत्वपुषि सति हे सुन्दरभुजे। अरालं पातालं त्रिदशनिलयः प्रापितलयः धरित्री निर्धूताययुरपि दिशः कामपि दिशम्। अजृम्भिष्टाम्भोधि घुमुघुमिति घूर्णन् सुररिपोः विबन्धाने वक्षस्त्वयि नरहरौ सुन्दरभुजे। नखक्रकचकप्रथिक्रतितदैत्यवक्षस्थली समुत्थरुधिरच्चटाच्छुरित बिम्बितं स्वं वपुः। विलोक्य रुषितः पुनः प्रतिमृगेन्द्रशङ्कावशात् य एष नरकेसरी स इह दृश्यते सुन्दरः। क्षितिरियं जनि संहृतिपालनैः निगरणोद्गरणोद्धरणैरपि वनगिरीश तवैव सती कथं वरदवामनभिक्षणमर्हति। भार्गवः किल भवन् भवान् पुरा कुन्दसुन्दरवनाचलेश्वर। अर्जुनस्य बलदर्पितस्य तु छेत्स्यति स्मरति बाहुकाननम्। आज्ञातवात्र भवती विदिता त्रयी सा धर्मं तदुक्तमखिलेन वनाद्रिनाथ। अन्यूनमाचरितुमास्तिकशिक्षणार्थम् अत्रावतीर्य किल सुन्दर राघवो भूः। वनगिरिपतिरीशितेति देवैस्त्रिपुरहर त्रिपुरघ्नचापभङ्गात् व्यगणि परशुरामदर्शितस्य स्वघधनुषः परिमर्शदर्शनाश्च। अनवाप्तमत्र किल लिप्स्यते जनैः न च लब्धमेतदिह भोक्तुमिष्यते। अनवाप्तमत्र किल नास्ति राम तत् जगति त्वया तृणमवैक्षि सुन्दर। शिखरिषु विपिनेष्वप्यापघाः स्वच्छतो यासु अनुभवसि रसज्ञो दण्डकारण्यवासान्। तदिह तदनुभूतौ साभिलाषोऽद्य राम श्रयसि वनगिरीन्द्रं सुन्दरी भूय भूयः। उपवनतरुषण्डैर्मण्डिते कण्डशैलप्रणयि भवदुधन्तोद्गायि गन्धर्वसिद्धे। वनगिरितटभूमिप्रस्तरे सुन्दरत्वं भजसि नु मृगयानानुद्रवश्रान्तिशान्तिम्। कुलेब्देहे किल दक्षिणस्य निवसन् दूरोत्तराम्भोधिगान् दैत्यानेकपदत्रिणाश्छिनयितीयं किं वदन्ती श्रुता। तत्रैवेश्वरमम्भसां व्यजयथास्तस्माद्वनाद्रीश्वर श्रीमन् सुन्दरसेतुबन्धनमुखाः क्रीडास्तवाडम्बरम्। रघुकुलतिलकत्वं जातु चित्यातु धानश्चलमृगमृगयायां सम्प्रसक्तः पुराभूः। तदुपजनितखेदश्चेदनायाद्यगायन्मधुकरतरुषण्डं रज्यसे किं वनाद्रिम्। हे सुन्दरैकतरजन्मनि कृष्णभावे द्वे मातरौ च पितरौ च कुले अपि द्वे। एकक्षणादनुगृहीतवतः फलं ते नीलाकुलेन सदृशी किल रुक्मिणी च। त्वं हि सुन्दर यदास्तनन्धयः पूतनास्तमधास्तदानु किं जीर्णमेव जठरे पयो विषं दुर्जरं वद तदात्मना सह। आश्रितेषु सुलभो भवन् भवान् मर्त्यतां यदि जगाम सुन्दर। अस्तु नाम तदुलूखले कियद् धामबद्ध इति किं तदारुधः। सुन्दरोरुभुजनन्दनन्दनस्त्वं भवन् भ्रमरविभ्रमालकः। मन्दिरेषु नवनीततल्लजं वल्लवीधियमुत व्यचूचुरः। कालियस्य पणतां शिरस्तु मे सत्कदम्बशिखरत्वमेव वा। वष्टिजुष्टवनशैलसुन्दर त्वत्पदाब्जयुगमर्पितं ययोः। गूहितस्वमहिमापि सुन्दरत्वं व्रजे किमिति शक्रमाक्रमीः। सप्तरात्रमदधाश्च किं गिरिं पृच्छतश्च सुहृदः किमक्रुधः। हे नन्दनन्दन सुसुन्दर सुन्दराह्व बृन्दावने विहरतस्तव वल्लवीभिः। वेणुध्वनिश्रवणतस्तरुभिस्तदा वै सग्रावभिर्जतु विलाय महो विलिल्ये। गायं गायं वनगिरिपते त्वं हि बृन्दावनान्तः। गोपीसङ्गैर्विहरसि यदा सुन्दरव्यूढबाहो। रासारम्भोत्सव बहुविध प्रेम सीमन्तिनीनां चेतश्चेतस्तव च तु तदा कां दशामन्वभूताम्। इङ्गितं निमिषितं च तावकं रम्यमद्भुतमतिप्रियङ्करं तेन कंसमुखकीटशासनं सुन्दराल्पकमपि प्रशस्यते। वाराणसीदहन पौण्ड्रकभौमभङ्गकल्पद्रुमाहरणशङ्करजृम्भणाद्याः अन्याश्च भारत बलक्रथनादयस्ते क्रीडासु सुन्दरभुजश्रवणामृतानि। त्वं हि सुन्दरवनाद्रिनाथ हे वेङ्कटाह्वय नगेन्द्रमूर्धनि देवसेवितपदाम्बुजद्वयः संश्रितेभ्य इह तिष्ठसे सदा। हस्तिशैलनिलयो भवन् भवान् साम्प्रतं वरदराजसाह्वयः इष्टमर्थमनुकम्पया तदत् विश्वमेव दयते हि सुन्दर। मध्ये क्षीरपयोधिशेषशयने शेषे सदा सुन्दर त्वं तद्वैभवमात्मनो भुवि भवत् भक्तेषु वात्सल्यतः। विश्राण्याखिलनेत्रपात्रमिह सन् सह्योद्भवायास्तटे श्रीरङ्गे निजधाम्नि शेषशयने शेषे वनाद्रीश्वर। कल्की भविष्यन् कलिकल्कदूषितान् दुष्टानशेषान् भगवन् हनिष्यसि। स एष तस्यावसरः सुसुन्दरः प्रसाधि लक्ष्मी स समक्षमेव नः। ईदृशास्त्वदवतारसत्तमाः सर्व एव भवताश्रितान् जनान् त्रातुमेव न कदाचिदन्यथा तेन सुन्दर भवन्तमाश्रये। त्वामामनन्ति कवयः करुणामृताब्धिं त्वामेव संश्रित जनिघ्नमुपघ्नमेषाम् येषां व्रजन्निह हि लोचन गोचरत्वं है सुन्दराह्व परिचस्करिषे वनाद्रिम्। अशक्यं नो किञ्चित्तव न च न जानासि निखिलं दयालुक्षन्ता चासि अहमपि न चागांसि तरितुम्। क्षमोतस्वच्छेषो ह्यगतिरिति च क्षुद्र इति च क्षमस्वैतावन्नो बलमिह हरे सुन्दरभुज। लङ्कायुद्धहतान् हरीन् द्विजसुतं शम्भूकदोषान्मृतं सान्दीपन्यभिजमृतं द्विजसुतान् बालांश्च वैकुण्ठगान्। गर्भञ्चार्जुनिसम्भवं युधधरस्वेनैव रूपेण यः स्वाभीष्टं मम मद्गुरोश्च ददसे नो किं वनाद्रीश्वर। आयोध्यिकान् सपशुकीटतृणांश्च जन्तून् किं कर्मणोऽनुबत कीदृशवेदनाढ्यान्। सायुज्यलभ्य विभवान् निजनित्यलोकान् सान्तानिकानगमयो वनशैलनाथ। हरितवारणभृत्य समाह्वयं करिगिरौ वरदस्त्वमपूर्विकाम् दृशमलम्भय एव हि सुन्दर स्फुटमदाश्च परशदमीदृशम्। इह च देव ददासि वरान् परान् वरद सुन्दर सुन्दरधोर्धर। वनगिरेर्भितस्तटमावसन् अखिललोचन गोचर वैभवः। इदमिमे शृणुमो मलयध्वजं नृपमिह स्वयमेव हि सुन्दर चरणसात्कृतवानिति तद्वयं वनगिरीश्वर जातमनोरथाः। विज्ञापनां वनगिरीश्वर सत्यरूपाम् अङ्गीकुरुष्व करुणार्णवमामकीनाम्। श्रीरङ्गधामनि यथापुरमेकतोऽहं रामानुजार्यवशगः परिवर्तिषीय। किञ्चेदञ्च विरिञ्च भावनवनाद्रीश प्रभो सुन्दर प्रत्याख्यानपराङ्मुखो वरदतां पश्यन्नवश्यं शृणु। श्रीरङ्गश्रियमन्वहं प्रगुणयन् त्वद्भक्तभोग्यतां कुरु। प्रत्यक्षं सुनिरस्तमेव विदधत् प्रत्यर्थिनां प्रार्थनम्। कारुण्यामृतवारिधे वृषपतेः सत्यसङ्कल्पन श्रीमन् सुन्दरयोग्यता विरहितान् उत्सार्य सद्वत्सल। क्षाम्यन् साधुजनैः कृतांस्तु निखिलानेवापचारान् क्षणात्। तद्भोग्याम् अनिशं कुरुष्व भगवन् श्रीरङ्गधामश्रियम्। इदं भूयो भूयः पुनरपि च भूयः पुनरपि स्फुटम् विज्ञीप्सामीत्यघतिरबुधः अनन्यशरणः। कृतागादुष्टात्मा कलुषमतिरस्मीत्यनवधेः दयायास्ते पात्रं वनगिरिपते सुन्दरभुज। श्रीवत्सचिह्नमिश्रेभ्यो नमवुक्तिमधीमहे यदुक्तयस्त्रयी कण्ठे यान्ति मङ्गल।